नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय। नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु। जयानन्दभूमन् जया पारधामन् जया मोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जया शेषबन्धो जय त्वं सदा मुक्तिदानेश सूनो। भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य स पुत्रान् कलत्रं धनं दीर्घमायुः लभे स्कन्दसायुज्यमन्ते नरः।